अथ श्रीवीरभद्रास्तोत्तरशतनामस्तोत्रम् ॐ वीरभद्रो महाशूरो रौद्रो रुद्रावतारकः श्यामाङ्गश्चोग्रदंष्ट्रश्च भीमनेत्रो जितेन्द्रियः ऊर्ध्वकेशो भूतनाथः खड्गहस्तस्त्रिविक्रमः विश्वव्यापी विश्वनाथो विष्णुचक्रविभञ्जनः भद्रकालीपतिर्भद्रो भद्राक्षाभरणान्वितः भानुदन्तभिदुग्रश्च भगवान् भावगोचरः चण्डमूर्तिश्चतुर्बाहुश्चतुरश्चन्द्रशेखरः सत्यप्रतिज्ञः सर्वात्मा सर्वसाक्षी निरामयः नित्यो निर्धूतपापौघो निर्विकल्पो निरञ्जनः भारते नासिकाच्छेदि भवरोगमहाभिषक् भक्तैकरक्षो बलवान् भस्मोद्धूलितविग्रहः दक्षानिर्धर्ममूर्तिश्च दैत्यसङ्घभयङ्करः पात्रहस्तः पावकाक्षः पद्मजाक्षादिवन्दितः मखान्तको महातेजा महाभयनिवारणः महावीरगणाध्यक्षो महाघोरनृसिंहजित् निःश्वासमारुतोद्धूतकुलपर्वतसञ्चयः दन्तनिष्पेषणारावमुखरीकृतदिक्तटः पादसङ्घट्टनोद्भ्रान्तशेषशीर्षसहस्रकः भानुकोटिप्रभाभास्वन्मणिकुण्डलमण्डितः शेषभूषश्चर्मवासाश्चारुहस्तोज्ज्वलत्तनुः उपेन्द्रेन्द्रयमादीनाम् देवानामङ्गरक्षकः पट्टसप्रासपरशुगदाद्यायुधशोभितः ब्रह्मादिदेवदुष्प्रेक्ष्य प्रभाशुम्भत्किरीटधृत् कूष्माण्डग्रहवेतालमारीगणविभञ्जनः क्रीडाकन्दुकिताचाण्डभाण्डकोटिविराजितः शरणागतवैकुण्ठब्रह्मेन्द्रामररक्षकः योगेन्द्रहृत्पयो जातमहाभास्करमण्डलः सर्वदेवशिरोरत्नसङ्घृष्टमणिपादुकः ग्रैवेजहारकेजूरकाञ्चीकटकभूषितः वागतीतो दक्षहरो वह्निजिह्वानिकृन्दनः सहस्रबाहुः सर्वज्ञः सच्चिदानन्दविग्रहः भयाह्वयो भक्तलोकारातितीक्ष्णविलोचनः कारुण्याक्षो गणाध्यक्षो गर्वतासुरदर्पहृत् सम्पत्करः सदानन्दो सर्वाभीष्टफलप्रदः नूपुरालङ्कृतपदो व्यालयज्ञोपवीतकः भगनेत्रहरो दीर्घबाहुर्बन्धविमोचकः तेजोमयः स कवचो भृगुश्मश्रुविलुम्पकः यज्ञपूरुषशीर्षघो यज्ञारण्यलवानलः भक्तैकवत्सलो देवसुलभस्याश्वतो निधिः सर्वसिद्धिकरो दान्तः सकलागमशोभितः भुक्तिमुक्तिप्रदो देवः सर्वव्याधिनिवारकः अकालमृत्युसंहर्ता कालमृत्युभयङ्करः ग्रहाकर्षणनिर्बन्धमारणोच्चाटनप्रियः परतन्त्रविनिर्बन्धः परमात्मा परात्परः स्वमन्त्रयन्त्रतन्त्रौघपरिपालनतत्परः श्रीवीरभद्रदेवस्य नाम्नामष्टोत्तरम् शतम् यः पठेत् प्रयतः शुद्धः स याति परमाङ्गतिम् इति श्रीवायुपुराणे हयग्रीवावतारविरचितम्
इति श्रीवायुपुराणे हयग्रीवावतारविरचितम् श्रीवीरभद्राष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। ओ